ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अधः पञ्चदशोऽध्यायः श्रीभगवानुवाचा ऊर्ध्वमूलमधशाकम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेदसवेदवित् अदच्छोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अदच्छमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येहततोपलभ्यते नान्तो न ना चादिर्न च सम्प्रतिष्ठा अस्वत् धमेन सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गताननि वर्धन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता निर्माणमोहादितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्तास्सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययन्तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रयं चक्षुस्पर्शनञ्च रसनं ग्राणमेव अधिष्ठायमनच्छायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि मोञ्जानं वा गुणान्वितम् विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनक्षैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजोविद्धिमामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीस्सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नै चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदै च रहमेव वेद्यो विदेव चाहम् द्वाविवौ पुरुषौ लोके क्षरश्छाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदारुतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्मात् क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक् म्मया नघा एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यच्छ भारता ॐ तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु